रजमोतबभ्रुः कृष्णः शनिपिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्री रविनन्दनाय। ॐ शं शनैश्चराय नमः। सुरासुरा किं पुरुषो गजेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तस्मै श्री रविनन्दनाय। शं शनैश्चराय नमः। नदा नरेन्द्र पशवो मृगेन्द्राः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेषाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। ॐ शं शनैश्चराय नमः। तिलैर्जवैर्माशकुडान्नदानैः लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ज्ञानगतोऽपि सूक्ष्मः तस्मै नमः श्री रविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टः त्वदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै श्री रविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिदारुग्यजुस्साममूर्तिः तस्मै नमः श्री रविनन्दनाय। तस्मै श्री रविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत् सौख्यं विभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रो अन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति न कदाचित् भविष्यति इति श्री दशरथशतं श्री शनैश्चराष्टकम् अथ शनिस्तोत्रम्।